नूनमर्चतोक्थानीरब्रवीतन सुतामत्सुरिन्द्रभोज्येष्ठम् नमस्य दासाः न किष्पद्रसीतरो हरीयदिन्द्रजच्छसे न किष्पानो मद्मना न किस्मस्व आनसे यये गयद्विदयते वसुमर्ताय दासुषे ईशानो अप्रतिष्कुत इन्द्रो अङ्गा कदामर्तमराधसम् पदाक्षुम्बामिव स्फुरत् कदा न स्वस्रवद्गिर इन्द्रो अङ्गा यच्छिद्धित्वा बहुभ्य आसुतावान् आविवासति उग्रम् तत्पत्यते सभ इन्द्रो अङ्गा स्वादोरित्ताभिषोपतो मद्भः पिबन्ति गौर्याः या इन्द्रेण स यावरीर्वृष्टामदन्ति शोभसे वस्मीरणस्वराज्यम् तास्य पृषदायुभस्तोमम् श्रीणन्ति प्रश्नायः प्रिया इन्द्रस्य धेनवो वज्रम् हिन्वन्ति सायकम्बस्मीरणस्वराज्यम् तास्य नमसा सहस्रपर्यन्ति प्रचेतसः प्रधान्यस्य नस्तिरे पुरूणि पूर्वचित्तयेव स्वीरणस्वराज्यम् इन्द्रो दधीच अस्तभिर्वृत्राण्यप्रातिष्पुतः जघानपतीर्नव इच्छन्न स्वस्य यच्छिरः पर्वतेष्वपसृतम् तद्वीदच्छर्यणावति अत्राहघोरमन्वदनामत्प्रष्टुरबीज्यम् इत्थानन्द्रमासो गृहे को अद्ययुङ्क्ते धुरिगारुतस्य सिमीवतो भामिनो दुर्घणायून् आसन्नेषोन्भृत्सुसामजो भोन्यलेषाम् भृत्या वृणधस्य जीवात् कयीषते दुज्यते को विभाय को वंसते सन्तमिन्द्रम् को अन्ति कस्तोकाय कयिभायोतराजेऽधिप्रवस्तन्वे एको जनाय को अग्निमीष्टे हविषा घृतेन सुताय जाता ऋतुभिर्ध्रुवेभिः कस्मै देवा आवहानासु होमकोमंसते वीतिहोत्रस्तु देवः त्वमङ्गप्रशंसितो देवस्य विष्टमत्यम् न त्वदन्योमघवन्नस्ति मध्येन्द्रब्रवीमि देवचाः माते राधांसि मातभूतयो वसोऽस्मान् कदाचनादभरन् विश्वादनमुपमिमीहि मानुषवसो निदर्शनिभ्यः